आज्ञायाः पालने नित्यं सोत्साहं तत्परो दृढः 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 निर्माणः सरलो यस्य कुर्यात् तत्सङ्गमादरात् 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 निर्माणः सरलो यस्य कुर्यात् तत्सङ्गमादरात्
निर्माणः सरलो यस्य कुर्यात् तत्सङ्गमादरात् निर्माणः सरलो यस्य कुर्यात् तत्सङ्गमादरात् निर्माणः सरलो यस्य कुर्यात् तत्सङ्गमादरात् अज्ञायः पालने नित्यं सोत्साहं तत्परो दृढः निर्माणः सरलो यस्य कुर्यात् तत्सङ्गमादरात् अज्ञायः पालने नित्यं सोत्साहं तत्परो दृढः निर्माणः सरलो यस्य कुर्यात् तत्सङ्गमादरात् अज्ञायः पालने नित्यं सोत्साहं तत्परो दृढः निर्माणः सरलो यस्य कुर्यात् तत्सङ्गमादरात् अज्ञायः पालने नित्यं सोत्साहं तत्परो दृढः निर्माणः सरलो यस्य कुर्यात् तत्सङ्गमादरात् अज्ञायः पालने नित्यं सोत्साहं तत्परो दृढः निर्माणः सरलो यस्य कुर्यात् तत्सङ्गमादरात् अज्ञायः पालने नित्यं सोत्साहं तत्परो दृढः निर्माणः सरलो यस्य कुर्यात् तत्सङ्गमादरात् अज्ञायः पालने नित्यं सोत्साहं तत्परो दृढः निर्माणः सरलो यस्य कुर्यात् तत्सङ्गमादरात् अज्ञायः पालने नित्यं सोत्साहं तत्परो दृढः निर्माणः सरलो यस्य कुर्यात् तत्सङ्गमादरात् अज्ञायः पालने नित्यं सोत्साहं तत्परो दृढः निर्माणः सरलो यस्य कुर्यात् तत्सङ्गमादरात् अज्ञायः पालने नित्यं सोत्साहं तत्परो दृढः निर्माणः सरलो यस्य कुर्यात् तत्सङ्गमादरात् अज्ञायः पालने नित्यं सोत्साहं तत्परो दृढः निर्माणः सरलो यस्य कुर्यात् तत्सङ्गमादरात् अज्ञायः पालने नित्यं सोत्साहं तत्परो दृढः निर्माणः सरलो यस्य कुर्यात् तत्सङ्गमादरात् अज्ञायः पालने नित्यं सोत्साहं तत्परो दृढः निर्माणः सरलो यस्य कुर्यात् तत्सङ्गमादरात् अज्ञायः पालने नित्यं सोत्साहं तत्परो दृढः निर्माणः सरलो यस्य कुर्यात् तत्सङ्गमादरात् अज्ञायः पालने नित्यं सोत्साहं तत्परो दृढः निर्माणः सरलो यस्य कुर्यात् तत्सङ्गमादरात्